इयं सीता मम सुता सहधर्मचरितवां प्रतीच्य चैनां भद्रन्ते पाणिं गृह्णीष्व पाणिना नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः रामः कमलपत्राक्ष सर्वसत्त्वमनोहर रूपदाक्षिण्यसम्पन्न प्रसूतो जनकात्मजे जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनाभिपालिता दासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजा न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरता पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाज्य च मैथिलीं समृद्धाद्धो गमिष्यामि मिषतां सर्वरक्षसां धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरैनं जहि रावणिं सकृदेव प्रपन्नाय तवास्मीति च याचते अभयं सर्वभूतेभ्यः ददामि एतद्व्रतं मम श्रीरामनवरत्नानि यः पठेत् भक्तिमान् नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम्।